श्रीगुरुभ्यो नमः हरि ओम् नेत्राजन्यः केतवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मत्स्याय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः वेङ्कटेशाय नमः वासुदेवाय नमः प्रचण्डाय नमः नन्दनाय पुरुषोत्तमाय नमः दक्षिणाय नमः सुरेन्द्राय नमः हरे नमः श्रीकृष्ण श्रीकृष्णपरब्रह्मणे नमः कृष्णपदजातः एते बम्बालकाः एते शामरोदनां ब्रह्मकर्मणमारभेत ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम नत्यम् ओम तत्सकरे एं नंबर को शक्ति महेन्द्रजनः प्रचोदयात् मापोज्योतिरसमृतं ब्रह्म भूर्भुवस्सुरं श्री भगवदाज्ञा भवत्रितं सुवेदवनविदे मुहूर्ते श्री महाविष्णुराज्ञावत्मनस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वयोसनन्दरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणदिग्भागे श्रीधरस्य वायुदिग्भागे महानद्योर्मध्ये षष्ठवर्तमानं व्यावहारिकचान्द्रमानेन श्रीप्लवनां संवत्सरे यत्र अनेन असन्तरतो वैशाखमासे भवक्षेत्र बलितो शुभवासरे शपनाक्षेत्र समयोगशपकरण एवं गुण विशेषविशिष्ठायां स्यां सेदमानस्य गोत्रस्य नाम्नस्य गौतमसूत्रस्य भोगिभुजङ्गमनुरामाशरणस्य दहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडनस्य दहकुटुम्बानां तिरुमलगोत्रस्य महिपालरेड्डिनस्य दहकुटुम्बानां कुडगलगोत्रस्य लक्ष्मणनस्य दहकुटुम्बानां ब्रह्मणशिगोत्रस्य अमरदीपनस्य दहकुटुम्बानां साङ्ख्यनगोत्रस्य श्रीधरनस्य विजयलक्ष्मीनस्य श्रीकान्तनस्य हनुमशानस्य वर्णिकानस्य श्रीनाथनस्य द्रवणतिनस्य दहात्नस्य सहकुटुम्बानां सुपर्णशिवोत्रस्य चन्द्रमूर्तिनस्य उत्तराषाढनक्षत्रः वैशालिनस्य अश्विनक्षत्रः सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनस्य सीतानन्दस्य ऋत्विक्नस्य सायरक्षितानन्दस्य सहकुटुम्बानां उपनयनगोत्रस्य अशोकनन्दस्य रघुपतिनन्दस्य कौशिकनन्दस्य तूर्णनन्दस्य सहकुटुम्बानां वसिष्ठमहर्षिगोत्रस्य सायिकृष्णनन्दस्य श्रावणीनन्दस्य श्रीहानन्दस्य सहकुटुम्बानां दक्षगोत्रस्य मुकेशसिंहनन्दस्य सोमनन्दस्य विकासानन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां दक्षिण महम्मदगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भानुदेवीनन्दस्य मिहिरानन्दस्य गौतमनन्दस्य दहकुटुम्बानां सूर्यनारायणमूर्तिनन्दस्य गरुडश्रीनन्दस्य दहकुटुम्बानां गौतमसूत्रस्य राजशेखरशर्मानन्दस्य श्रीलक्ष्मीनन्दस्य साईकिरणशर्मानन्दस्य प्रियाङ्कानन्दस्य आयुष्मान् भवानन्दस्य दहकुटुम्बानां पैडिपालगोत्रस्य बाबूरानन्दस्य शिवकुमारानन्दस्य कृष्णकिरणनन्दस्य विनय कार्तिकनन्दस्य दृष्टिमानन्दस्य कियानन्दस्य रोहितानन्दस्य दहकुटुम्बानां बालगोत्रस्य वेङ्कटरमणारेड्डिनन्दस्य श्रीदेवीनन्दस्य दायिमाश्विनन्दस्य दायिमनोदरानन्दस्य दहकुटुम्बानां गौतमसूत्रस्य पट्टाभिरामाशरणनन्दस्य भरणिनक्षत्रः माधवीनन्दस्य पूर्वाषाढानक्षत्रः सहकुटुम्बानां भार्गवसूत्रस्य रविचन्द्रनन्दस्य आश्लेषनक्षत्रः राम अनिलानन्दस्य विशाखानक्षत्रः सहकुटुम्बानां आत्रेयगोत्रस्य हेमन्त्रिनन्दस्य शतभिषानक्षत्रः लक्ष्मीविजयनन्दस्य भूपानक्षत्रः लक्ष्मीदक्षानन्दस्य शतभिषानक्षत्रः सहकुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य रुणानन्दस्य फल्गुननन्दस्य सहकुटुम्बानां रामानुजगोत्रस्य सन्दीपनन्दस्य श्रावणीनन्दस्य श्रेयांसनन्दस्य सहकुटुम्बानां उपनयनगोत्रस्य शिवशङ्कररेड्डिनन्दस्य दोषानन्दस्य दायिष्ठानन्दस्य अभिनवनन्दस्य सहकुटुम्बानां सनातनगोत्रस्य किशननन्दस्य महादेवनन्दस्य सत्यप्रकाशं चैतन्यं सहकुटुम्बानां कौण्डिन्यगोत्रस्य प्रतापनन्दस्य रत्नदायनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य शशानन्दस्य रम्यानन्दस्य बालचतुर्वेदनन्दस्य हे त्रिपुरश्रीनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य बाललक्ष्मीनन्दस्य सर्वनन्दस्य हरिदशत्रिनन्दस्य हरिश्रीकार्तिकनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य पल्लवीनन्दस्य शङ्कुकानन्दस्य शतादृक्नन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य प्रदीप्नन्दस्य पद्मावतीनन्दस्य वसन्तीनन्दस्य बालमहेशनन्दस्य सहकुटुम्बानां पालकुलगोत्रस्य महेन्द्ररेड्डिनन्दस्य गीतानन्दस्य ऋषिकरेड्डिनन्दस्य सहकुटुम्बानां सनातनगोत्रस्य अशोकयानन्दस्य लक्ष्मीवान् सन्तोषनन्दस्य नवदीपनन्दस्य कार्तिकनन्दस्य भवनस्य स्वातिनन्दस्य सहकुटुम्बानां वशिष्ठगो महाराष्ट्रस्य किरणकुमारनन्दस्य प्रियाङ्कानन्दस्य दीक्षितानन्दस्य जयरामनन्दस्य सहकुटुम्बानां आदिलश्रोत्रस्य रामदासनन्दस्य रेणुकानन्दस्य रावणस्य चिरञ्जीवनन्दस्य सहकुटुम्बानां चरपणगोत्रस्य वेणुगोपालरेड्डिनन्दस्य उमादेवीनन्दस्य हरिवर्धनरेड्डिनन्दस्य हरिवर्धनरेड्डिनन्दस्य सहकुटुम्बानां पशुपलेट्वस्य सत्यनारायणस्य चन्द्रकानन्दस्य नवीनकुमारस्य विवेकानन्दस्य राहस्य लक्ष्मणस्य सहकुटुम्बानां मन्दिरश्रोत्रस्य श्रीनिवासानन्दस्य
మందిరానికి లక్ష్మీ సాయికృష్ణ నక్షత్రం సహకుటుంబం కశ్యపృషోత్తరస్య నిఖిలం అనశనం చ రియానం సహకుటుంబం నిత్యం బయటగొత్రస్య సరోజినమయం చ భాగ్యనం చ శ్రీనివాసం చ కవితనం చ విద్యార్థం సహస్రం సహకుటుంబం సౌరాజగోత్రస్య ఇంద్రాణం చ మోహన్ శివకుమారం చ సుధీనం చ అభిషేకం చ సహకుటుంబం అక్షతగోత్రస్య బాలశంకరనాయుడు వంశ అనితానాయుడు వంశ రమయానాయుడు వంశ అనేషనాయుడు వంశ సహకుటుంబానం శివగోత్రస్య శంకరరాజు శైలధనం శివంకరం శివానంద సహకుటుంబం శివగోత్రస్య శంకరానంద పద్మనాభం సహకుటుంబానం శివగోత్రస్య గంగాధరనంశ మాధవనంశ సాహిత్యానంశ సహకుటుంబానం చంద్రకులభద్ర సంతోషమనం సర్వేదనం వెంకటమ్మనం సహకుటుంబానం వార్తలు సత్య ప్రభాజీవనంస్య సాంబశివ దీపనం శైలనం శృతినం సాధ్యనం సహకుటుంబానం జిలగరగోత్రస్య పవన్ కుమారం స పద్మనాథనం నిరంజనం సాంగనం సహకుటుంబం బాలకులగోత్రస్య ప్రదీపనికం చ కరుణానం చ కర్ణికానం సహకుటుంబానం వినోదగోత్రస్య వెంకట సుబ్బారెడ్డి సంజీవ కుమారం చ బాల కొండరెడ్డి సహకుటుంబానం మార్కండేయగోత్రస్య అచ్యుతరావణం శుభానందం సంవేదనం చరితనం సహకుటుంబానం మార్కండేయగోత్రస్య రామ్మోహన్ ప్రియంకానం గాయత్రికానం ప్రీతనం సహకుటుంబానం పరిగోత్రస్య మహేశం విజయలక్ష్మణం వినయ్ కుమార్ కృష్ణ సంజీవనం సహకుటుంబానం యాగకులభద్రస్య మోహన్ రెడ్డి నంచ వాణం ఋషికేశ్ రెడ్డి సహకుటుంబం వీరభద్రస్య రాకేష్ అందించ సహకుటుంబానం శనకులభద్రస్య నరేష్ అందించ నాగరాణి నంచ మహేశ్వరుని కార్తీకంచ అమృతం మనమనం సహకుటుంబం వీరభద్రస్య వికాసాన్నిచ పావని నంచ లక్ష్మీశ్వరం వైభవనం సహకుటుంబానం శివకులభద్రస్య రాజేంద్ర సురేఖం శివరామకృష్ణ ప్రసన్న బాలాజీ ప్రసన్న కళావతిని సహకుటుంబానం దేవద్రస్య వీర వెంకట సత్యనారాయణ బ్రహ్మణంస వాయన శివనంస లక్ష్మీ సీతానందం సహకుటుంబానం ఇలవరోద్రస్య రవీంద్రనాథ్ రెడ్డి నుంచి ఉభయం విహారిక రెడ్డి నుంచి కార్తీక రెడ్డి నుంచి రామసుబ్బారెడ్డి నుంచి నాగలక్ష్మి సహకుటుంబానం పంటలభద్రస్య శ్రీనివాస రెడ్డి నుంచి స్వాతినం సాధిష్ రెడ్డి నుంచి రేఖా రెడ్డి నుంచి నితీష్ రెడ్డి నుంచి సహకుటుంబానం కౌండరసూద్రస్య శ్రీశరణం నుంచి సరితనం చూడడం నుంచి సహకుటుంబానం కష్టపరిచేత సనుండం అభిషేకం సహకుటుంబానం కష్టపరిచేత ద్రోహం కుమార్ అనుమాన దర్శనం మానసం సహకుటుంబానం పట్టుకలభద్రస్య మనందేనం నుంచి విజయలక్ష్మణం నుంచి చరణ్ నుంచి కళావతినం నుంచి సహకుటుంబానం విశ్వపుత్రస్య రవికుమారం విద్యా పుణ్యమానం రోషిలక్ష్మి గోహేశం దుఃఖమానం సహకుటుంబానం పట్టుకున్నభద్రస్య వెంకట రమానం రజనీ కృష్ణనం వాయు జగనం సహకుటుంబానం వశిష్ఠపుత్రస్య ఉదయకాండం అంకితానం అంకితం కృష్ణకనం చిరైకనం సహకుటుంబానం కశ్యపపుత్రస్య లక్ష్మీ కుమారిణ సతీశం దుర్గలలితనందిస్య సహకుటుంబానం చరుగుణాలభద్రస్య నరసింహారెడ్డి కల్పనారెడ్డి మనిషిరెడ్డి కృష్ణారెడ్డి ప్రేమరెడ్డి సహకుటుంబానం ప్రసలభద్రస్య అభిషేకం రేణుకానం చరిత్రం రేయంతం సహకుటుంబానం పాండులభద్రస్య దక్షిణ లింగకృణ రాజేశ్వర హిందికాచల మహిళనం సహకుటుంబానం తాబేలిభద్రస్య వెంకట రమణంద్ర యామి చంద్రనాథ లోకేశ్వర మహేశ్వరం సహకుటుంబానం భారద్వాజత్ర దత్తచనం సోమానం వినాయకనం సహకుటుంబానం గురమేలభద్రస్య పరశంబరం సంగీతనం సహకుటుంబానం శుభభద్రస్య సదానందనాన్ని సుజాతానంద శారణంత గీతానంత విఘ్నేశ్వరంత సహకుటుంబానం
हर्षट्लवत्रस्य प्रवीण कुमार नामनीस्य राणी दुर्गादेवी नामनीस्य केतन वेंकटरामस्य नामनीस्य कीर्ति नामनीस्य सहकुटुंबानां निपुणवत्रस्य श्रीनिवास श्रीधरामस्य वल्मीनस्य मल्लेशंस्य पद्मावती नामनीस्य सहकुटुंबानां मार्कण्डेयवत्रस्य श्रीकांत नामनीस्य महेश्वर दक्षितम आश्रम सहकुटुंबानां पशुनेटवत्रस्य अशोक कुमारस्य शारदानांस्य हरीशंस्य विक्टोरियानांस्य दियानांस्य विद्यानामनीस्य सहकुटुंबानां पांडवगोत्रस्य बालकृष्णनामस्य मंदिरानंस्य नीलानंद तेजस्वीनामस्य मेघस्वीनामस्य देवांशानंस्य सहकुटुंबानां बडगरश्वरस्य गजपतिनामस्य मणिकुमार श्रीगौण कृष्णानंस्य अभिनामस्य पादशारदानंस्य श्रीनामस्य सहकुटुंबानां गर्भगोत्रस्य दयानन्दयादनामस्य वरलक्ष्मीनामस्य वाणेशनन्दनामस्य नागराजयादनामस्य सहकुटुंबानां मूलमालगोत्रस्य रोशन्नामस्य हिन्दूनामस्य अच्युतानामस्य निष्ठानामस्य सहकुटुंबानां साई किरणांस्य प्रतिभानंस्य षण्मुखानंदानंस्य सहकुटुंबानां पौषालंस्य साईबाबानंस्य विजयपद्मनामस्य ऐश्वर्यानंस्य हेमानंस्य किशोरनामस्य सहकुटुंबानां आनंदगोत्रस्य राजलिंगनामस्य चंद्रकरणामस्य ईश्वरनामस्य अमृतानामस्य नवीनामस्य सप्तानामस्य हरिशनामस्य वर्णामस्य विश्वानामस्य देवानामस्य सहकुटुंबानां जानकुलगोत्रस्य सीतारामारणंस्य माधुरीनामस्य नागसुध चैतन्यानंस्य सहकुटुंबानां शक्तिबालगोत्रस्य वेंकटनागसुरेशानंस्य प्रभादेवीनामस्य प्रभादेवीनामस्य सांबशिव साई श्यामनस्य लक्ष्मी राशनां सहकुटुंबानां पैटिबालगोत्रस्य मणिकण्ठनामस्य साहित्यनां सहकुटुंबानां दामर्गोत्रस्य रावणस्य लक्ष्मणं सहकुटुंबानां अपोनस्य गोत्रस्य वंशी कृष्णनामस्य हिमदनामस्य सहकुटुंबानां गुरुकुलगोत्रस्य कृष्णनामस्य रजनीकुमार साईकुमारस्य उमा साई वैष्णव सुब्रह्मण्यस्य राजलक्ष्मणं सहकुटुंबानां जमदग्निगोत्रस्य शंकरनामस्य शोभानंस्य शिवकुमारस्य राजीवनंस्य गायत्रीनंस्य महेशचंद्रयानं सहकुटुंबानां मादर्लगोत्रस्य भास्करनामस्य लक्ष्मीनामस्य नीरजनामस्य ग्रेशान्नामस्य सहकुटुंबानां पालकुलगोत्रस्य कृष्णारेड्डिनामस्य अमानंस्य साईप्रीतं रेड्डिनं सहकुटुंबानां लक्ष्मणगोत्रस्य शरत्चन्द्ररेड्डिनं सुप्रियांश भगवान् शोभनं सहकुटुंबानां कुटुंबगोत्रस्य हर्षवर्धनेड्डिनं मनेजनंस्य नरसिंहनायुडु मिन्मुदनं सहकुटुंबानां मुदनकुलगोत्रस्य भरतप्रसाद नारायण विकासमेनन सहकुटुंबानां मुदनकुलगोत्रस्य नवीन कुमार नामस्य गीतानं सहकुटुंबानां चंद्रपालगोत्रस्य हरिप्रसाद रेड्डन ज्योतिनाथ विजयप्रसाद रेड्डी मुनिप्रसाद रेड्डन सहकुटुंबानां नागलगोत्रस्य भानुमूर्तिनामस्य श्रवणक्षेत्र पुष्पलता हस्तनक्षेत्रः रविकुमार स्वातिनक्षेत्रः सहकुटुंबानां नागेश्वरगोत्रस्य मोहननामस्य नवराजनामस्य कृतिकनक्षेत्रः साईकृतिकनस्य हस्तनक्षेत्रः सहकुटुंबानां महिपालगोत्रस्य वेंकटनामयनस्य जयेशनक्षेत्र कल्याणनामस्य पुनर्वसनक्षेत्रः सहकुटुंबानां नागेश्वरगोत्रस्य हर्षनामस्य कृतिकानक्षेत्रः तेजस्वीनामस्य ज्येष्ठनक्षेत्रः मायानामस्य स्थानक्षेत्रः सहकुटुंबानां बसरेड्डिगोत्रस्य
సాయినాథనాన్య మాధవీనాన్య సాయి సోనాన్య సాయి సోనాన్య సాయి శరణం సాయకుమానం భారతదేశ రతన్ భారత సంజనంత ఐశ్వర్య హర్షితనం కార్తీకరాజం సాయకుమానం బస్వంద బ్రహ్మణిస్వత్రస్య నాగరాజనాన్య శ్రీలతనాన్య శివకుమారనాన్య ఆకాంక్షనాన్య సహాయకుమానం కౌండన్యవత్రస్య ధైర్యమౌనం రాణిందనుకుమార్ నిఖితం అశోచనం సహాయకుమానం కౌండన్యవత్రస్య నరసింహవర్ణన్య మాధవనాన్య ఆశ్రయానంత కళ్యాణం సహాయకుమానం విష్ణువత్రస్య విద్యురాజనంత జ్యోతిజాన పుష్పనం సహాయకుమానం మార్గవత్రస్య వెంకటసత్యనారాయణంత శ్రీలతనంత దేశ వివేకం దేశ జీవికం సహాయకుమానం పరశురామవత్రస్య జయకుమారంత మృగశిలా నక్షత్ర तारादेव से विशाख नक्षत्र आर्यन लक्ष्मी नक्षत्र अधीन से मका नक्षत्र कौन निवृत्त से वाजवा नम्य से काव्य नम्य से प्राणी निरस्तन सहाकुटुंबनम कौंडन्यवत्रस्य वासवनम्यस्य काव्यनम्यस्य प्रणवनम्यस्य सहाकुटुंबमार्गवत्रस्य हनुमन्तरनम्यस्य लक्ष्मीनम्यस्य पार्दानम्यस्य स्वातिनम्यस्य रुक्मिणं साहित्यनं सहाकुटुंबानं शर्वणवत्रस्य वेङ्कटरेड्डिनम्यस्य वनदनम्यस्य विनयरेड्डिनम्यस्य विकासरेड्डिनम्यस्य सहाकुटुंबानं पुनर्वत्रस्य कोटेश्वरं देशकुमारस्य वेङ्कटरेड्डिनम्यस्य सहाकुटुंबानं पैठेनवत्रस्य संतोषकुमारनम्यस्य जाह्नवीनम्यस्य सम्पत्कुमारनम्यस्य प्रियङ्कानम्यस्य देवीनम्यस्य अश्वनकृष्ण पारावनं सहाकुटुंबानं वादेवत्रस्य संध्याराणीनम्यस्य रघुनम्यस्य भास्करं सहाकुटुंबानं पेण्डुकुलपत्रस्य अनुपमस्य प्रियङ्कानं सहाकुटुंबानं कुलपत्रस्य रामवंश राणीनं सहाकुटुंबानं मोल्कुलपत्रस्य शेषिज्योतिनम्यस्य भामतिनं सहाकुटुंबानं कौशिकपत्रस्य सन्दीप बदनम्यस्य सौम्या बदनम्यस्य मंजरी बदन सुनीति बदनं सहाकुटुंबानं कौशिकस्य अनिलम्यस्य इन्द्रजयंस्य आयत्यं लक्ष्मीनायकं सहाकुटुंबानं इन्द्रकुलपत्रस्य भारतवर्षस्य फणिरानन्दस्य आत्रेयवर्षस्य वेङ्कटगोपालकृष्णान्यस्य नागपालसरस्वतीचित्रं सुबर्ण सागुणं नायकवर्षस्य योगाम्बान्यस्य सहकुटुम्बमन्त्रिस्य रतनं सहकुटुम्बनं देववर्षस्य जगन्मोहन सहकुटुम्बं नायकवर्षस्य गन्नाचन्द्रसेन सहकुटुम्बनं पशुपलवर्षस्य रुधिरामलक्ष्मणस्य सहकुटुम्बान्त्रे भगवदाज्ञापत्रित्यर्थं राजसंज्ञानस्य देवी पशुदेवता पूजाञ्च करिष्यामि ध्यानन्तरमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते श्रीमातृ महाध्यायामि ध्यानमर्पयामि आवाहयामि सिंहासनार्थं नक्षत्रमर्पयामि पादयोः पादिनर्पमस्य अर्घ्यमर्पयामि मुखे शुद्ध आसमनेन आत्मनेनर्पयामि श्रीमातृ नमः वस्त्रेकमात्रं पुष्पनर्पयामि श्रीमातृ नमः यज्ञवेदार्थं मनग्नार्थं पुष्पन्नर्पयामि श्रीमातृनानावदा परिमलपत्रपुष्पपूजाङ्गरिष्यामि दक्षते नमः विकृत्यै नमः विद्याय नमः श्रद्धाय नमः विभूत्यै नमः सरस्वत्यै नमः परमात्मने नमः वाचे नमः पद्मालयाय नमः पद्माय नमः जय नमः स्वाहाय नमः शिवाय नमः शिवाय नमः जल्याय नमः हिरण्मयाय नमः लक्ष्म्याय नमः नित्यपुष्टाय नमः विभावत्यै नमः आदित्याय नमः नित्याय नमः वेत्याय नमः वसुदाय नमः कमलाय नमः कान्ताय नमः कामाक्षय नमः क्रोधसम्भवाय नमः अनुग्रहप्रदाय नमः बुद्धये नमः अनगाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्ताय नमः तुष्टये नमः दारिद्र्यनाशिन्ये नमः प्रीतिपुष्करिण्ये नमः शान्ताय नमः सप्तमाल्याम्बराय नमः जय नमः भास्कर्ये नमः दुर्वाय यशस्विन्ये नमः वसुन्धराय नमः उदाराङ्गाय नमः हरिण्ये नमः हेममालिन्ये नमः धनदान्ये व्यक्त्ये नमः शुद्धये नमः श्रेयसौम्ये नमः ध्रुववेश्वरसानन्दाय नमः वरलक्ष्म्ये नमः वसप्रदाय नमः हिरण्यप्राकाराय नमः समुद्रतनयाय नमः दियाय नमः मङ्गलादेव्ये नमः विष्णुवाक्यस्तरस्वताय नमः नारायण समाश्रिताय नमः दारिद्र्यवंशिन्ये नमः सर्वभद्रवारिण्ये नमः नमः दुर्गाय नमः महाकाल्याय नमः ब्रह्मा विष्णु शिवात्मिकाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नमः
श्रीमात्रे महानानमय परिमलपत्र पुष्पपूजां समर्पयामि धूपम् साक्षात् देवन्दर्शे नैवेद्यमं भोर्वस्वः तत्सवितुर्वरेण्यं शुद्धात्मनेन्द्रस्यं श्रीमात्रे नमः कर्पूरनीराजनम् नीराजनन्दर्शयं नीराजनानन्दरुद्ध आचमनेन समर्पयामि मन्त्रपुष्पम् सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्मा शिवामि आशीर्वादा शिवं वेदशिवनिद्या मन्त्रपुष्पनर्पयामि लक्ष्मीनमस्कार साष्टांग पूजा समर्पयामि मन्त्रहीनं गयाहीनं भक्तिहीनं परमेश्वरे पूजनं या देवा परिपूर्णं लक्ष्मणया देवाहन षोडशोपचार पूजां समर्पयामि